पार्श्वे भं भरताय नमः वैमत्राय तदवा तद दक्षिणे लक्ष्मण देवाय नमः वैमत्राय तद दक्षिणे शत्रुघ्न देवाय नमः वैमत्राय सर्वतो दक्षिणे ह्रीं अं अञ्जनी माताय नमः आवाहयामि। रामचन्द्रस्य वामपार्श्वस्य उर्मुले विभीषणाय नमः वैमत्राय ओम सुग्रीवाय नमः वैमत्राय ओम जम्बवानाय नमः वैमत्राय रामचन्द्रस्य चतुर्पार्श्वे अङ्गदादि वानर सेनागणभ्यो नमः आवाहयामि। तथा रामचन्द्रस्य सम्मुखे नळाय नमः वैमत्राय द्वारपाल नीलाय नमः वैमत्राय रामचन्द्रस्य दक्षिणपार्श्वस्य उर्मुले रामभक्तस्य हनुमत महाबलाय नमः आवाहयामि। अत्र आगच्छ ओम अष्टादशाक्षर हनुमान मन्त्रस्य रामचन्द्र ऋषि देवी गायत्री छन्द छन्द श्री हनुमत महाबल देवता हुं बीजं हुं शक्ति तव पूजन विनियोगः ओम नमो अंगुष्ठाभ्यां नमः भगवते तर्जनीभ्यां स्वाहा आञ्जनेय मध्यमाभ्यां वस महाबलानामिकाभ्यां रामदूताय कनिष्ठाभ्यां वस स्वाहा करतलकपुष्टाभ्यां वस ओम नमो हृदयाय नमः भगवते शिरसे स्वाहा आञ्जनेय शिखाय वस महाबलाय कवचाय हुं रामदूताय नेत्राभ्यां वस स्वाहा करतलकपुष्टाभ्यां वस ध्यानं पुनः मंगलम কই চুপ যাবে বসিবু নলে গুরেই তুরেই পিটি চুপ যাবে বসিবু নলে গুরেই তুরেই পিটি গোড়েই গোড়েই কুহନ୍ତିନି ଗୁରେଇ ତୁରେଇ। ओम महाशैल समुदपाट्यं धावन्तं रावणं प्रति तिष्ठ तिष्ठ रणे दुष्ट घोर रावण समुद्रसुजं लाक्षारसारणं रौद्रं कारान्तगजमोपमं ज्वलद्यग्निलसोन्नेत्र सूर्यकोटि समप्रभम् अङ्गदादि महावीरै वेष्टितं रुद्ररूपिणम् एवं रूपं हनुमन्तं ध्यायते सर्वफलप्रदं। पूर्वतो हनुमत महाबलाय अभय चरणाजुगले स्वागतार्थं कुसुमाञ्जलिं समर्पयामि। ओम नमो भगवताय नमः रामदूताय नमः भैमत्राय च ओम फाल्गुन सखाय नमः भैमत्राय च ओम मितविक्रमाय नमः भैमत्राय च ओम रणवीराय नमः भैमत्राय च ओम वीरवीराय नमः भैमत्राय च ओम संकटमोचनाय नमः भैमत्राय च ओम वज्रगदाहस्ताय नमः भैमत्राय च ओम अंजनीपुत्राय नमः भैमत्राय च ओम महाबलाय नमः भैमत्राय च ओम लक्ष्मण प्राणदात्राय नमः भैमत्राय च ओम सीतामाता शोकविनाशकाय नमः भैमत्राय च ओम दशग्रीवाय नमः भैमत्राय च ओम संकटमोचनाय नमः भैमत्राय च श्री श्री ओम अखंड ब्रह्मपुरुषाय नमः भैमत्राय च ओम रामदूताय नमः भैमत्राय च ओम फाल्गुन सखाय नमः भैमत्राय च ओम भूर्भुवस्व नमो भगवते आञ्जनेय महाबलाय रामदूताय नमः भैमत्राय च तम संघाय स्वामिनः सर्वान् ओम केसरी नन्दनाय नमः भैमत्राय च ओम वायुपुत्राय नमः भैमत्राय च ओम सूर्य शिष्याय नमः भैमत्राय च यागत यस्थित अत्राधिष्ठानं कुरु एष घटे अवतार अवतार सीतारामाभ्यां संघाय सपर्वसत हनुमत महाबलाय एष घटे अवतार अवतार भवन्तु ये सन्निधनं मत्कृताभिजां सेवां कुरु ओम आवाहनं संस्थापनं सन्निधानं सन्निरोधनं सकलं श्रीस्वासिकावजं नेत्राभ्यां भूषण करतलं पृष्ठाभ्यां अस्त्रावडवकुण्ठं धनुमुद्रामलिकरणं परमीकरणानि च।